ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हर्दिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते सन् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 18 पाठः गतपाठः प्रवृत्तः। अस्मिन् 18 पाठे तत्र ओः प्युञ्जपरे इति सूत्रस्य ण्यन्तात् सनि परतः प्रयोगे सत्यपि प्रयोगः भवति इति तत्र वक्तुम् अत्र कानिचन उदाहरणानि तस्य सूत्रस्य च स्मारणं विगतपाठेषु यत् कृतं तस्य अवशिष्टानि उदाहरणानि लीलावयिषति, जिजावयिषति, नुनावयिषति इत्यादीनि साधितानि। नुनावयिषति इति तु दलप्रयोजनपरकम् उदाहरणं भवति। तदनन्तरम् अपरे किं नाम पवर्गयणजकाराः अपराः अपेक्षिताः, अह परः येभ्यः इति। यदि तथा नास्ति तर्हि तु अभ्यासस्य उकारस्य इत्त्वं न भवति। यथा बुभूषति, अत्र पवर्गात् परतः ऊकारः वर्तते, अभ्यासोकारात् परतः विद्यमानस्य पवर्गात् परतः ऊकारः वर्तते, अतः अभ्यासेत्त्वं न भवति। ततः स्रवति शृणोति द्रवति इत्यादि सूत्रेण विकल्पेन इत्त्वमपि स्मारितं। तत्रापि सन्नन्तात् ण्यन्तात् सन्नन्तस्य उदाहरणद्वयं सिस्रावयिषति सुस्रावयिषति इति इत्त्वविकल्पोपेतम् उदाहरणद्वयम् अस्माभिः पठितं। ततः अपरे इत्येव इत्युक्तं शुश्रूषते। ततः स्तौतिण्योरेव षण्यभ्यासात् इति सूत्रम् अस्माभिः पठितं। नाम शुश्रूषते इति स्रवति शृणोति इत्येतस्य दलप्रयोजनम् अथवा प्रत्युदाहरणमिति वक्तुं शक्यते। तदनन्तरं षत्वव्यवस्था दृष्टा। तत्र स्तौतिण्योरेव षण्यभ्यासात् इति सूत्रम् अस्माभिः पठितं। सूत्रस्य अर्थः दृष्टः। अभ्यासेणः परस्य स्तौतिण्यन्तयोः एव सस्यशः स्यात्, शभूते सनि नान्यस्य। ततः तुष्टूषति इति उदाहरणं स्तु धातोः साधितं। ततः ण्यन्तात् ण्यन्ते अभ्यासात् परतः विद्यमानस्य सकारस्य षत्वस्य उदाहरणार्थं तु स्वप् ञष्वप् इति धातुः स्वीकृतः। तत्र द्युतिस्वाप्योः सम्प्रसारणम् इत्यनेन सम्प्रसारणे सति सुष्वापयिषति। अत्रापि अभ्यासात् परतः विद्यमानस्य सकारस्य षत्वं भवति। एवमेव साधधातोः सृषाधयिषति इत्यपि उदाहरणं तत्र अस्माभिः साधितं। ततः च प्रत्युदाहरणम् अत्र अस्माभिः पठ्यमानम् आसीत्। तत्र पृष्टं स्तौतिण्योः इति किं नाम एतयोरेव भवति, नान्यस्य। सिच धातुः न तु स्तुरूपः न च ण्यन्तः, अतः प्रकृते अभ्यासात् परतः विद्यमानस्य षत्वं न भवति। सिशिक्षा इत्येव सन्नन्तः धातुः भवति, सिशिक्षा इति तु न भवति। यदि स्तौतिण्योः इति नोच्येत तर्हि तु अत्रापि षत्वापत्तिः स्यात्, अनिष्टं रूपं लभ्येत इति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। सिषाधयिषति इति अत्रापि ण्यन्तत्वात् अभ्यासेण परस्य सस्यषत्वमिति भावः। सिशिक्षति इति सेक्तुम् इच्छति इत्यर्थः। सिच धातोः सन् हलन्ताच्च इति कित्वान् लघुपदगुणः। अभ्यासेण परस्य सस्य चेत् षत्वं तर्हि स्तौतिण्योरेव इति नियमान् नश इति भावः इति च तत्र अस्माभिः पठितम्। अस्तु, एतावान् विशेषाः अस्माभिः पठ्यमानस्य अस्य प्रकरणस्य गते पाठे प्रवृत्तः अयं सन्प्रकरणस्य 18 पाठः अस्माकं क्रमे प्रवृत्तः अभूत्। तत्र
अधुना तावत् तिङन्ते सन् प्रकरणस्य अस्य 19 पाठः अस्मत्क्रमे आरब्धो भवति। तत्र सिशिक्षा नाम स्तौत्रिण्योरेव षण्यभ्यासात् इत्यत्र स्तौत्रिण्योः इति किम् इति तलकृत्यं यदारब्धं तत्र सिशिक्षा इति सन्नन्तः योऽयं धातुः साधितः तस्य रूपाणि अधुना कथयामः। लटि सिशिक्षति, सिशिक्षतः, सिशिक्षन्ति, सिशिक्षसि, सिशिक्षथः, सिशिक्षथः, सिशिक्षामि, सिशिक्षावः, सिशिक्षामः। लिटि सिशिक्षाञ्चकार, सिशिक्षाञ्चकृतुः, सिशिक्षाञ्चक्रुः, सिशिक्षाञ्चकर्थ, सिशिक्षाञ्चकृतुः, सिशिक्षाञ्चक्र, सिशिक्षाञ्चकार, सिशिक्षाञ्चकर, सिशिक्षाञ्चकृव, सिशिक्षाञ्चकृम। भूरिटि सिशिक्षां बभूव, सिशिक्षां बभूवतुः, सिशिक्षां बभूवुः, सिशिक्षां बभूविथ, सिशिक्षां बभूवथुः, सिशिक्षां बभूव, सिशिक्षां बभूव, सिशिक्षां बभूविव, सिशिक्षां बभूविम। असिरिटि सिशिक्षामास, सिशिक्षामासतुः, सिशिक्षामासुः, सिशिक्षामासिथ, सिशिक्षामासतुः, सिशिक्षामास, सिशिक्षामास, सिशिक्षामासिव, सिशिक्षामासिम मासिम। लुटि सिशिक्षिता, सिशिक्षितारौ, सिशिक्षितारः, सिशिक्षितासि, सिशिक्षितास्थः, सिशिक्षितास्था, सिशिक्षितास्मि, सिशिक्षितास्वः, सिशिक्षितास्मः। लृटि सिशिक्षिष्यति, सिशिक्षिष्यतः, सिशिक्षिष्यन्ति, सिशिक्षिष्यसि, सिशिक्षिष्यथः, सिशिक्षिष्यथ, सिशिक्षिष्यामि, सिशिक्षिष्यावः, सिशिक्षिष्यामः। लोटि सिशिक्षतु, सिशिक्षतात्, सिशिक्षतां, सिशिक्षन्तु, सिशिक्ष, सिशिक्षतात्, सिशिक्षतं, सिशिक्षत, सिशिक्षाणि, सिशिक्षाव, सिशिक्षाम। लङि असिशिक्षत्, असिशिक्षत्, असिशिक्षताम्, असिशिक्षन्, असिशिक्षः, असिशिक्षतम्, असिशिक्षत, असिशिक्षम्, असिशिक्षाव, असिशिक्षाम। ततः विधिनिङि सिशिक्षेत्, सिशिक्षेतां, सिशिक्षेयुः, सिशिक्षेः, सिशिक्षेतं, सिशिक्षेत, सिशिक्षेयं, सिशिक्षेव, सिशिक्षेम। आशीर्लिङि सिशिक्षयात्, सिशिक्षयास्तां, सिशिक्षयासुः, सिशिक्षयाः, सिशिक्षयास्तं, सिशिक्षयास्त, सिशिक्षासं, सिशिक्षास्व, सिशिक्षास्म। लुङि असिशिक्षीत्, असिशिक्षिष्टाम्, असिशिक्षिषुः, असिशिक्षीः, असिशिक्षिष्टम्, असिशिक्षिष्टा, असिशिक्षिषम्, असिशिक्षिषम्, असिशिक्षिष्व, असिशिक्षिष्म। ततः लृङ्लकारे असिशिक्षिष्यत्, असिशिक्षिष्यताम्, असिशिक्षिष्यन्, असिशिक्षिष्यः, असिशिक्षिष्यतम्, असिशिक्षिष्यत, असिशिक्षिष्यम्, असिशिक्षिष्याव, असिशिक्षिष्याम। समीचीनम् इति इमानि अत्र रूपाणि भवन्ति। अग्रे कः विचारः अस्ति ग्रन्थकारेण क्रियमाणः इति पश्यामः। तत्र कथयति ननु परिशिशिक्षति इत्यत्र अभ्यासेण परस्य सस्य कथंशत्वं मानव स्तौतिण्योरेविति नियमात् एवं किल स्थादिष्वभ्यासेन चाभ्यासस्य इति षत्वस्याप्यनेन नियमेन निवृत्तेरित्यत आह उपसर्गात् इति। मूले पश्यन्तु उपसर्गात् तु स्थादिष्वभ्यासेन चाभ्यासस्य इति षत्वं परिशिषक्षति सिशिक्षति इति साधितं खलु अस्माभिः। कथयति स्तौत्रिण्योरेविति नियमेन मध्ये अपवादन्यायबलात् आदेशप्रत्ययोः इति षत्वमेव बाध्यते इति भावः एवं किल। अतः प्रकृते परि इति उपसर्गपूर्वकस्य तु षत्वं भवत्येव इति भावः। अतः सिशिक्ष इति आसीत्, अतः परिशिशिक्ष इति भवत्येव इति न्यायः च तद् मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते नो न तु उत्तरान्।
स्थादिष्वभ्यासेन चाभ्यासस्य इति स्मर्तव्यम्। एवं खलु। अतः परिशिशिक्षा इति अत्र धातुः भवति। परिशिशिक्षति इति मूले एकं रूपं दत्तमस्ति, अन्यानि रूपाणि वयं वदामः। तत्र लटि परिशिशिक्षति, परिशिशिक्षतः, परिशिशिक्षन्ति, परिशिशिक्षसि, परिशिशिक्षथः, परिशिशिक्षथ, परिशिशिक्षामि, परिशिशिक्षावः, परिशिशिक्षामः। लिटि परिशिशिक्षाञ्चकार, परिशिशिक्षाञ्चक्रतुः, परिशिशिक्षाञ्चक्रुः, परिशिशिक्षाञ्चकर्थ, चक्रथुः, परिशिशिक्षाञ्चक्रुः। सम्यक्। ततः अग्रे उत्तमपुरुषः परिशिशिक्षाञ्चकार, परिशिशिक्षाञ्चकर, परिशिशिक्षाञ्चक्रुः, परिशिशिक्षाञ्चक्रिम। एवं खलु। ततः भुविलिटि परिशिशिक्षां बभूव, परिशिशिक्षां बभूवतुः, परिशिशिक्षां बभूवुः, परिशिशिक्षां बभूविथ, परिशिशिक्षां बभूवतुः, परिशिशिक्षां बभूव, परिशिशिक्षां बभूविथ नैव परिशिशिक्षां बभूव, परिशिशिक्षां बभूविव, परिशिशिक्षां बभूविम। असिलिटि परिशिशिक्षामास, परिशिशिक्षामासतुः, परिशिशिक्षामासुः, परिशिशिक्षामासिथ, परिशिशिक्षामासतुः, परिशिशिक्षामास, परिशिशिक्षामास, परिशिशिक्षामासिव, परिशिशिक्षामासिम। लुटि परिशिशिक्षिता, परिशिशिक्षितारौ, परिशिशिक्षितारः, परिशिशिक्षितासि, परिशिशिक्षितास्थः, परिशिशिक्षितास्थ, परिशिशिक्षितास्मि, परिशिशिक्षितास्वः, परिशिशिक्षितास्मः। लृटि परिशिशिक्षिष्यति, परिशिशिक्षिष्यतः, परिशिशिक्षिष्यन्ति, परिशिशिक्षिष्यसि, परिशिशिक्षिष्यथः, परिशिशिक्षिष्यथ, परिशिशिक्षिष्यामि, परिशिशिक्षिष्यावः, परिशिशिक्षिष्यामः। लोटि परिशिशिक्षतु, परिशिशिक्षतात्, परिशिशिक्षतं, परिशिशिक्षत, परिशिशिक्ष, परिशिशिक्षतात्, परिशिशिक्षतं, नैव प्रथमपुरुषं मया सम्यक् न उक्तवान् अहं। प्रथमपुरुषं पुनः वदामि। परिशिशिक्षतु, परिशिशिक्षतात्, परिशिशिक्षतां, परिशिशिक्षन्तु, परिशिशिक्ष, परिशिशिक्षतात्, परिशिशिक्षतं, परिशिशिक्षत, परिशिशिक्षाणि, परिशिशिक्षाव, परिशिशिक्षाम। लङि पर्यशिशिक्षत्, पर्यशिशिक्षतां, पर्यशिशिक्षन्, पर्यशिशिक्षः, पर्यशिशिक्षतं, पर्यशिशिक्षत, पर्यशिशिक्षं, पर्यशिशिक्षाव, पर्यशिशिक्षाम। विधिः परिशिशिक्षेत्, परिशिशिक्षेतां, परिशिशिक्षेयुः, परिशिशिक्षेयः, परिशिशिक्षेतं, परिशिशिक्षेत, परिशिशिक्षेयं, परिशिशिक्षेव, परिशिशिक्षेम। आशीर्लिङ्गि परिशिशिक्षात्, परिशिशिक्षास्तां, परिशिशिक्षासुः, परिशिशिक्षाः, परिशिशिक्षास्तं, परिशिशिक्षास्त, परिशिशिक्षासं, परिशिशिक्षास्व, परिशिशिक्षास्म। लङि पर्यशिशिक्षीत्, पर्यशिशिक्षिष्टां, पर्यशिशिक्षिषुः, पर्यशिशिक्षीः, पर्यशिशिक्षिष्टं, पर्यशिशिक्षिष्ट, पर्यशिशिक्षिषं, पर्यशिशिक्षिष्व, पर्यशिशिक्षिष्म। लृङ्लकारे पर्यशिशिक्षिष्यत्, पर्यशिशिक्षिष्यतां, पर्यशिशिक्षन्, पर्यशिशिक्ष्यः, पर्यशिशिक्ष्यः, पर्यशिशिक्षतं, पर्यशिशिक्षिष्यत्। पुनः वदामि उत्तमपुरुषे पर्यशिशिक्ष्यं, पर्यशिशिक्षाव, पर्यशिशिक्षाम। समीचीनम्। अग्रे
स्तौतिर्ण्योरेव षण्यभ्यासात् इत्यत्र षणि इति किमर्थमुक्तं तद् पृच्छति। षणि किमिति मूले उक्तं खलु। षणि किं तिष्ठा सति कथयति। कृतशत्वनिर्देशः किमर्थम् इति प्रश्नः। कथयति तिष्ठा सति इति धात्वादेः इति षस्य सत्त्वे स्था इत्यस्य द्वित्वे अभ्यासहरस्वे इत्वे आदेशप्रत्यययोः इति षत्वं कृतशत्वे सन्न्येवायं नियमः। एवं खलु। अत्र तु सनः षत्वाभावेन नियम अप्राप्तेः षत्वं निर्बाधमिति भावः वा न वा। अतः अत्र षत्वं न भवति। स्थातुमिच्छति तिष्ठा सति। सम्यक्। तिष्ठास इति सन्नन्तः धातुः भवति। अत्र षण्रूपः सन्नास्ति, षरूपः सन्नास्ति इति कृत्वा प्रकृते नाम षणि एवमुक्तं खलु। तिष्ठा सति प्रकृते षत्वं न भवति। आमां नाम प्रकृते यः नियमः कृतः किम् अभ्यासेन स्वरस्य स्तौतिर्ण्योरेव सस्य शः स्यात् न तु स्यात् शभूते सनि नान्यस्य। एवं खलु। यदि शभूते सनि इति नोच्येत तर्हि तिष्ठा सति इत्यत्र षरूपसनः अभावे अभ्यासात् परतः नाम अभ्यासात् उत्तरखण्डस्य सस्य षत्वं न स्यात्। तत्तु अपेक्षितम्। एतदर्थं षणि इत्युक्तमिति भावः। सम्यक्। अस्तु। लटि तिष्ठा सति तिष्ठा सतः तिष्ठा सन्ति तिष्ठा ससि तिष्ठा सत्थः तिष्ठा सतः तिष्ठा सामि तिष्ठा सावः तिष्ठा सामः। समीचीनं। ततः लिट् तिष्ठासाञ्चकार तिष्ठासाञ्चक्रतुः तिष्ठासाञ्चक्रुः तिष्ठासाञ्चक्रथ तिष्ठासाञ्चक्रतुः तिष्ठासाञ्चक्र तिष्ठासाञ्चकार तिष्ठासाञ्चक्र तिष्ठासाञ्चक्रिव तिष्ठासाञ्चक्रिव। भुविरिटि तिष्ठासां बभूव तिष्ठासां बभूवतुः तिष्ठासां बभूवुः तिष्ठासां बभूविथ तिष्ठासां बभूवथुः तिष्ठासां बभूव तिष्ठासां बभूव तिष्ठासां बभूविव तिष्ठासां बभूविव। असिरिटि तिष्ठासामासा तिष्ठासामासतुः तिष्ठासामासुः तिष्ठासामासिथ तिष्ठासामासतुः तिष्ठासामासा तिष्ठासामासा तिष्ठासामासिव तिष्ठासामासिम। लुटि तिष्ठासिता तिष्ठासितारौ तिष्ठासितारः तिष्ठासितासि तिष्ठासितास्थः तिष्ठासितास्था तिष्ठासितास्मि तिष्ठासितास्वः तिष्ठासितास्मः। लृटि तिष्ठासिष्यति तिष्ठासिष्यतः तिष्ठासिष्यन्ति तिष्ठासिष्यसि तिष्ठासिष्यथः तिष्ठासिष्यथः तिष्ठासिष्यामि तिष्ठासिष्यावः तिष्ठासिष्यामः। लोटि तिष्ठासतौ तिष्ठासतात तिष्ठासतां तिष्ठासन्तु तिष्ठासः तिष्ठासतात तिष्ठासतं तिष्ठासत तिष्ठासानि तिष्ठासाव तिष्ठासाम। लङि अतिष्ठासत् अतिष्ठासताम् अतिष्ठासन् अतिष्ठासः अतिष्ठासतम् अतिष्ठासत अतिष्ठासम् अतिष्ठास्व अतिष्ठास्म। विधिनिङि तिष्ठासे तिष्ठासेतां तिष्ठासेयुः तिष्ठासेः तिष्ठासेतं तिष्ठासेत तिष्ठासेयं तिष्ठासेव तिष्ठासेम। आशिलिङ्गि तिष्ठास्यात् तिष्ठास्यास्तां तिष्ठास्यासुः तिष्ठास्याः तिष्ठास्यास्तं तिष्ठास्यास्त तिष्ठास्यासं तिष्ठास्यास्व तिष्ठास्यास्म। लुङि अतिष्ठासीत् अतिष्ठासिष्टाम् अतिष्ठासिषु अतिष्ठासीः अतिष्ठासिष्टम् अस्तिष्ठासिष्ट अतिष्ठासिषम् अस्तिष्ठासिष्व अतिष्ठासिष्म। लृङि अतिष्ठासिष्यत् अतिष्ठासिष्यताम् अतिष्ठासिष्यन् अतिष्ठासिष्यः अतिष्ठासिष्यतम् अतिष्ठासिष्यत अतिष्ठासिष्यम् अतिष्ठासिष्याव अतिष्ठासिष्याम। सम्यक्। अग्रे कथयति सुषुप्सति। किमर्थमिदं कथयति। स्वपधातोः सनि रुदविदमोह ग्रहिष्वपि पृच्छस्संशयतिकित्वात् वचिष्वपि यजादिनां कृते इति सम्प्रसारणे कृते द्वित्वम्। एवं खलु। सुप्सुप् स सुसुप्स सुषुप्स कित्वान्न लघुपदगुणः
एवं खलु तदेव इहापि स्तौतिन्योरेव इति नियमो न भवति सनः षत्वाभावात् इति भावः अतः अभ्यासोत्तरखण्डस्य सस्य षत्वं भवत्येव इति भावः एवं खलु कथयति ननु षणि इणः परस्य सस्य चेत् षत्वं तर्हि स्तौतिन्योः एव इति तावदेव अस्तु अभ्यासादिति किमर्थम् इत्यद आह मूले उक्तं खलु अभ्यासात् न सूत्रार्थकरणवेलायाम् अभ्यासेन इति सूत्रार्थः लब्धः कुतः लब्धः सूत्रे विद्यमानात् अभ्यासात् इति पदात् लब्धः खलु अस्य विचारः वस्तुतः अग्रिम इण धातुमादाय करिष्यते इणम् इकं च अस्तु तर्हि सुषुप्सति इत्येतस्य आदौ रूपाणि कथयामः तद् षणि किम् इत्येतस्य उदाहरणमिदं भवति नाम प्रत्युदाहरणं दलप्रयोजनपरकम् उदाहरणं यथा तिष्ठासति इति पठितं तद्वत् सुषुप्सति इति भावः समीचीनं रूपाणि वदामः लटि सुषुप्सति सुषुप्सतः सुषुप्सन्ति सुषुप्ससि सुषुप्सथः सुषुप्सथ सुषुप्सामि सुषुप्सावः सुषुप्सामः लिटि सुषुप्साञ्चकार सुषुप्साञ्चक्रतुः सुषुप्साञ्चक्रुः सुषुप्साञ्चकर्थ सुषुप्साञ्चक्रतुः सुषुप्साञ्चक्र सुषुप्साञ्चकार सुषुप्साञ्चकर सुषुप्साञ्चकृव सुषुप्साञ्चकृम भुलिटि सुषुप्सां बभूव सुषुप्सां बभूवतुः सुषुप्सां बभूवुः सुषुप्सां बभूविथ सुषुप्सां बभूवथुः सुषुप्सां बभूव सुषुप्सां बभूव सुषुप्सां बभूविव सुषुप्सां बभूविम असिलिटि सुषुप्सामास सुषुप्सामासतुः सुषुप्सामासुः सुषुप्सामासिथ सुषुप्सामासथुः सुषुप्सामास सुषुप्सामास सुषुप्सामासिव सुषुप्सामासिम लुटि सुषुप्सिता सुषुप्सितारो सुषुप्सितारः सुषुप्सितासि सुषुप्सितास्थः सुषुप्सितास्थः सुषुप्सितास्मि सुषुप्सितास्वः सुषुप्सितास्मः लृटि सुषुप्सिष्यति सुषुप्सिष्यतः सुषुप्सिष्यन्ति सुषुप्सिष्यसि सुषुप्सिष्यथः सुषुप्सिष्यथः सुषुप्सिष्यामि सुषुप्सिष्यावः सुषुप्सिष्यामः लोटि सुषुप्सतु सुषुप्सतात् सुषुप्सतां सुषुप्सन्तु सुषुप्सस्व नैव सुषुप्स सुषुप्सतात् सुषुप्सतं सुषुप्सत सुषुप्साणि सुषुप्सानि सुषुप्साव सुषुप्साम लङि असुषुप्सत् असुषुप्सताम् असुषुप्सन् असुषुप्सः असुषुप्सतम् असुषुप्सत असुषुप्सम् असुषुप्साव असुषुप्साम विधिलिङि सुषुप्सेत् सुषुप्सेतां सुषुप्सेयुः सुषुप्सेः सुषुप्सेतं सुषुप्सेत सुषुप्सेयं सुषुप्सेव सुषुप्सेम आशीर्लिङि सुषुप्स्यात् सुषुप्स्यास्तां सुषुप्स्यासुः सुषुप्स्याः सुषुप्स्यास्तं सुषुप्स्यास्त सुषुप्स्यासं सुषुप्स्यास्व सुषुप्स्यास्म लुङि असुषुप्सीत् असुषुप्सिष्टाम् असुषुप्सिषुः असुषुप्सीः असुषुप्सिष्टम् असुषुप्सिष्ट असुषुप्सिषम् असुषुप्सिष्व असुषुप्सिष्म लृङि असुषुप्सिष्यत् असुषुप्सिष्यताम् असुषुप्सिष्यन् असुषुप्सिष्यः असुषुप्सिष्यतम् असुषुप्सिष्यत असुषुप्सिष्यम् असुषुप्सिष्याव असुषुप्सिष्याम इति अत्र रूपाणि भवन्ति अधुना अग्रिमः विचारः आरभ्यते तत्र उक्तं खलु व्याख्यातः आरब्धः खलु अवतरणिका कृता खलु किं ननु षणि इणः परस्य सस्य चेत् षत्वं तर्हि स्तौतिन्योः इत्येतावदेव अस्तु अभ्यासादिति किमर्थम् इत्यत आह अभ्यासादित्युक्तेर्नेः मूले पश्यन्तु अभ्यासादित्युक्तेर्नेः निषेधः इह नाम क्व इण प्रतीशिषति इक् अधीशिषति कथयति प्रतीशिषति कथयति कथमत्र अभ्यासात् इति सूत्रे पठितं प्रकृतप्रयोगस्य साधनाय उपकरोति इति कथयन् अस्ति इणधातोः सनि
इ स अजादेर्द्वितीयस्य इति स इत्यस्य द्वित्वे अभ्यासे त्वम् एवं खलु नाम स इति प्रथमः स इति यः तस्य इसि स इति जातं खलु ततः इह शभूते सनि इसि स इति जातं खलु तस्य षत्वम् इसि ष किं लब्धम् एतावता इसि ष एवं खलु कथयति इह शभूते सनि इणगतौ इति धातोः परस्य सस्य षत्वं भवत्येव एवं खलु धातोः यः इकारः ततः परतः अभ्यासः तस्य सस्य षत्वं भवत्येव कथयति अभ्यासेन परत्वे सत्येव नियमप्रवृत्तेरिति भावः अभ्यासेन पर इ यः वर्तते सः तु नाभ्यासः खलु इति भावः अतः अत्र षत्वं भवत्येव अभ्यासेन इति नोच्येत यदि तर्हि अपि किं प्रकृते प्रवृत्तिः भवेत् वा इणधातोः सनि नाम अत्र णिच् प्रत्ययोऽपि भवति वा तथा नास्ति खलु इणः अत्र सन् परतः भवति आमां परन्तु एषः विषयः स्थादिष्वभ्यासेन चाभ्यासस्य नैव एतत् सन्दर्भे तु अयं निषेधः नास्ति अभ्यासादित्युक्तेः नेहनिषेधः स्थादिष्वभ्यासेन चाभ्यासस्य इत्यत्र तु अभ्यासात् इति नोक्तम् अभ्यासात् कोक्तं स्तौतिन्योरेव षण्यभ्यासात् इति एवं खलु तर्हि प्रकृते वस्तुतः इणधातुः इक् च यः धातुः वर्तते तस्य तु सन् नाम अयं नाम स्तु धातुः अपि एषः नास्ति किञ्च णिज्रूपोऽपि अयं धातुः नास्ति खलु नाम ण्यन्तोऽपि अयं धातुः नास्ति खलु अतः अत्र दलप्रयोजनं किमर्थं शङ्क्यमानम् अस्ति इति कात्र ग्रन्थकारस्य दृष्टिः इति चिन्तनीयमस्ति वस्तुतः अत्र सूक्ष्मतया कथं चिन्तनीयं नाम सर्वोऽपि विचारः कदा अस्ति यदि सूत्रे अभ्यासात् इति नोपात्तं भवेत् वा न वा तर्हि सूत्रार्थः कथं स्यात् न सूत्रं कियत् स्यात् स्तौतिन्योः एव इति स्यात् वा न वा तथा चेत् सूत्रार्थः अपि कथं लभ्येत अभ्यासेन परस्य इत्येवं न लभ्येत इणः परस्य स्तौतिन्योः एव सस्यशः स्यात् इति नियमः भविष्यति वा न वा स्तु अपि च ण्यन्तधातुभिन्नः यः धातुः वर्तते यथा इण इक् तत्र इणः परतः सस्यषत्वं न भविष्यति तत्तु अनिष्टम् अतः अभ्यासादित्युक्ते सति तु प्रकृते अधि क्षन्तव्यं प्रति इ प्रति इ सि स इत्यवस्थायां तत्र सि यः अभ्यासरूपः अस्ति यत्र सकारः वर्तते सः सकारात् परतः नास्ति इणः परतः अस्ति इणकः धातोः एव इकारः इणप्रत्याहारे तस्य अन्तर्भावः भवति संयोगवशात् अयं धातुरपि इण एव अस्ति अतः प्रकृते इ इत्येतस्मात् अनभ्यासात् परतः विद्यमानस्य अभ्यासस्य सस्यषत्वस्यापि निषेधः स्यात् प्रति शिषा इति अपेक्षितं षत्वं नोपलभ्येत तदर्थं प्रकृते अभ्यासस्य इति वक्तव्यम् एवं खलु अग्रे अस्तु तर्हि एवमत्र सङ्गतिः कर्तव्या रूपाणि कथयामः प्रतीशिषा इति प्रतिउपसर्गपूर्वस्य इति धातोः इणगतौ इति धातोः सन्नन्तं रूपम् इदं भवति
ईणगतौ इति धातुः तत्र अदादिगणे अस्माभिः पठितः वर्तते। अस्तु, तर्हि अत्र लटि प्रति उपसर्गोऽपि भवत्येव। लटि प्रतीशिषति, प्रतीशिषतः, प्रतीशिषन्ति, प्रतीशिषसि, प्रतीशिषथः, प्रतीशिषथ, प्रतीशिषामि, प्रतीशिषावः, प्रतीशिषामः। लिटि प्रतीशिषाञ्चकार, प्रतीशिषाञ्चक्रतुः, प्रतीशिषाञ्चक्रुः, प्रतीशिषाञ्चकर्थ, प्रतीशिषाञ्चक्रतुः, प्रतीशिषाञ्चक्र, प्रतीशिषाञ्चकार, प्रतीशिषाञ्चक्र, प्रतीशिषाञ्चकृव, प्रतीशिषाञ्चकृम। भूलिटि प्रतीशिषां बभूव, प्रतीशिषां बभूवतुः, प्रतीशिषां बभूवुः, प्रतीशिषां बभूविध, प्रतीशिषां बभूवथुः, प्रतीशिषां बभूव, प्रतीशिषां बभूव, प्रतीशिषां बभूविव, प्रतीशिषां बभूविम। असिलिटि प्रतीशिषामासा, प्रतीशिषामासतुः, प्रतीशिषामासुः, प्रतीशिषामासिथ, प्रतीशिषामासथुः, प्रतीशिषामासा, प्रतीशिषामासा, प्रतीशिषामासिव, प्रतीशिषामासिम। लुटि प्रतीशिषिता, प्रतीशिषितारौ, प्रतीशिषितारः, प्रतीशिषितासि, प्रतीशिषितास्थः, प्रतीशिषितास्थ, प्रतीशिषितास्मि, प्रतीशिषितास्वः, प्रतीशिषितास्मः। लृटि प्रतीशिषिष्यति, प्रतीशिषिष्यतः, प्रतीशिषिष्यन्ति, प्रतीशिषिष्यसि, प्रतीशिषिष्यथः, प्रतीशिषिष्यथः, प्रतीशिषिष्यामि, प्रतीशिषिष्यावः, प्रतीशिषिष्यामः। लोटि प्रतीशिषतु, प्रतीशिषतात्, प्रतिशिषतां, प्रतिशिषन्तु, प्रतीशिष, प्रतिशिषतात्, प्रतिशिषतं, प्रतिशिषत, प्रतिशिषाणि, प्रतिशिषाव, प्रतिशिषाम। समीचीनं। ततः लङि प्रत्यैशिषत्, प्रत्यैशिषतां, प्रत्यैशिषन्, प्रत्यैशिषः, प्रत्यैशिषतं, प्रत्यैशिषत, प्रत्यैशिषाणि, प्रत्यैशिषाव, प्रत्यैशिषाम। सम्यक्। ततः विधिलिङि प्रतीशिषेत्, प्रतीशिषेतां, प्रतीशिषेयुः, प्रतीशिषेः, प्रतीशिषेतं, प्रतीशिषेत, प्रतीशिषेयं, प्रतीशिषेव, प्रतीशिषेम। आशीलिङि प्रतीशिष्यात्, प्रतीशिष्यास्तां, प्रतीशिष्यासुः, प्रतीशिष्याः, प्रतीशिष्यास्तं, प्रतीशिष्यास्त, प्रतीशिष्यासं, प्रतीशिष्यास्व, प्रतीशिष्यास्म। ततः लुङि प्रत्यैशिषीत्, प्रत्यैशिष्टां, प्रत्यैशिष्टां नैव प्रत्यैशिषीत्, प्रत्यैशिशिष्टां, प्रत्यैशिशिषुः, प्रत्यैशिषीः, प्रत्यैशिशिष्टं, प्रत्यैशिशिष्ट, प्रत्यैशिषं, प्रत्यैशिषं, प्रत्यैशिषिष्व, प्रत्यैशिशिष्म। लृङि प्रत्यैशिशिष्यत्, प्रत्यैशिशिष्यतां, प्रत्यैशिशिष्यन्, प्रत्यैशिशिष्यः, प्रत्यैशिशिष्यतं, प्रत्यैशिशिष्यत, प्रत्यैशिशिष्यं, प्रत्यैशिशिष्याव, प्रत्यैशिशिष्याम। लुङ् लृङ्षु आट् अपि च आटश्चति वृद्धिः, एतद्वयमपि अवश्यं स्मर्तव्यम्। एवमेव अधि उपसर्गपूर्वकः इक् धातुः। इक् अधीशिषति इति कथयति। अस्यापि इ इत्येव खलु अवशेषः। अतः अत्रापि सर्वोऽपि स एव विचारः वर्तते, यथा गतसूत्रे कृतः तावदेव। अत्र गत उदाहरणे कृतः, अत्र उपसर्गभेदः अस्ति तावदेव। तदेव व्याख्याता कथयति अधीशिषतीत्यप्येवं, नाम तत्रापि एवमेव विचारः सिद्धान्तो वा अवगन्तव्यः। तत्र लटि अधीशिषति, अधीशिषतः, अधीशिषन्ति, अधीशिषसि, अधीशिषथः, अधीशिषथ, अधीशिषामि, अधीशिषावः, अधीशिषामः। कोऽर्थः? अध्येतुमिच्छति इत्यर्थः। लिटि अधीशिषाञ्चकार, अधीशिषाञ्चक्रतुः, अधीशिषाञ्चक्रुः, अधीशिषाञ्चकर्थ, अधीशिषाञ्चक्रतुः, अधीशिषाञ्चक्र, अधीशिषाञ्चकार, अधीशिषाञ्चकर, अधीशिषाञ्चकृव, अधीशिषाञ्चकृम। भुविलिटि अधीशिषां बभूव, अधीशिषां बभूवतुः, अधीशिषां बभूवुः, अधीशिषां बभूविध, अधीशिषां बभूवथुः, अधीशिषां बभूव, अधीशिषां बभूव, अधीशिषां बभूविव, अधीशिषां बभूविम। असिलिटि अधीशिषामासा, अधीशिषामासतुः, अधीशिषामासुः, अधीशिषामासिथ, अधीशिषामासथुः, अधीशिषामास,
अधीशिषामास अधीशिषामासिव अधीशिषामासिन लुटि अधीशिषिता अधीशिषितारौ अधीशिषितारः अधीशिषितासि अधीशिषितास्थः अधीशिषितास्थः अधीशिषितास्मि अधीशिषितास्वः अधीशिषितास्मः ततः लृटि अधीशिषिष्यति अधीशिषिष्यतः अधीशिषिष्यन्ते अधीशिषिष्यसि अधीशिषिष्यथः अधीशिषिष्यथः अधीशिषिष्यामि अधीशिषिष्यावः अधीशिषिष्यामः लोटि अधीशिषतु अधीशिषतात् अधीशिषताम् अधीशिषन्तु अधीशिष अधीशिषतात् अधीशिषतम् अधीशिषत अधीशिषाणि अधीशिषाव अधीशिषाम लङि अध्यैशिषत् अध्यैशिषताम् अध्यैशिषन् अध्यैशिषः अध्यैशिषतम् अध्यैशिषत अध्यैशिषम् अध्यैशिषाव अध्यैशिषाम विधिङि अधिशिषेत् अधिशिषेताम् अधीशिषेत् अधिशिषेताम् अधीशिषेयुः अधीशिषेः अधीशिषेतम् अधीशिषेत अधीशिषेयम् अधीशिषेव अधीशिषेम आशीर्लिङि अधीशिष्यात् अधीशिष्यास्ताम् अधीशिष्यासुः अधीशिष्याः अधीशिष्यास्तम् अधीशिष्यास्त अधीशिष्यासम् अधीशिष्यास्व अधीशिष्यास्म लुङि अध्यैशिषीत् अध्यैशिषिष्टाम् अध्यैशिषिषुः अध्यैशिषिषुः अध्यैशिषीः अध्यैशिषिष्टम् अध्यैशिषिष्ट अध्यैशिषम् अध्यैशिषिष्व अध्यैशिषिष्म लृङ्लकारे अध्यैशिषिष्यत् अध्यैशिषिष्यताम् अध्यैशिषिष्यन् अध्यैशिषिष्यः अध्यैशिषिष्यतम् अध्यैशिषिष्यत अध्यैशिषिष्यम् अध्यैशिषिष्याव अध्यैशिषिष्याम इति इमानि अत्र रूपाणि भवन्ति। इदानीम् अग्रे कः विशेषः उच्यमानः वर्तते तदपि पश्यामः। आम्, अस्य प्रकरणस्य सम्प्रकरणस्य अन्तिमं सूत्रम् अधुना वयं पठन्तः स्मः। इदं सूत्रम् अपि षत्वसम्बद्धं वर्तते। सूत्रं भवति एवं सस्विदि स्वदिसहीनान् च इति व्याख्यातापि इङ्गितं करोति। सस्विदि प्रकृते सः इति प्रथमान्तं पदं भवति। स्विदि स्वदिसहीनान् इति षष्ठ्यन्तं षष्ठीविभक्तेः बहुवचनान्तं पदं भवति। च इति तु अव्ययपदं भवति। ततः कथयति व्याख्याता सस्विदीति छेदः स्तौतिन्योरेव षण्यभ्यासात् इति सूत्रं स्तौतिवर्ज्यम् अनुवर्तते। सहे साडस्सः इत्यतः स इति षष्ठ्यन्तं च तदाह अभ्यासेन इति सूत्रार्थः द्रष्टव्यः। अभ्यासेन परस्य णन्तानाम् येषां सस्य स एव नशः। व्याख्याता कथयति सकारविधिर्नियमार्थः इत्याह सस्य स एव इति। किं कथयति षणि परे कथयति सनि स्तौत्रिण्योरेव षण्यभ्यासात् इति नियमात् उत्तरखण्डस्य षत्वाभावे अग्रे अग्रिमः विचारः अस्ति। आदौ तत्र उदाहरणानि पश्यामः। अत्र कानि उदाहरणानि सम्भवन्ति। मूले किमुक्तं सिस्वेद यशति सिस्वाद यशति सिसाह यशति नाम स्विदधातोः सिस्वेद यशति इति उदाहरणं, स्वदधातोः सिस्वाद यशति इति उदाहरणं, सह धातोः सिसाह यशति इति च उदाहरणं प्रकृते प्रदत्तं वर्तते इति भावः। तदेव किमपि नास्ति। गतसूत्रेण यः नियमः विहितः अभ्यासेन परस्य णन्तानाम् येषां सस्य शः एव भवति नाम सस्य षकारः एव भवति इति षत्वं तु न भवति
षणि परतः। तर्हि तत् षत्वं केन प्राप्तं भवति इत्येतस्मिन् विषये अपि अत्र अस्माभिः द्रष्टव्यम्। अस्तु, प्रथमं रूपं दत्तमस्ति सिस्वेद यशति। स्विद इति धातुः अत्र भवति। वस्तुतः षत्वं केन आदेशप्रत्ययोः इत्यनेन प्राप्तं भवति इति भावः। सम्यक्। तत्र स्वेदयितुम् इच्छति इति विग्रहे सति निश्चिदा गात्रप्रक्षरणे इति धातुः पूर्वं पठितः अस्ति खलु। तत्र स्विदधातोः सन् एवं खलु, तस्य नैव स्विदधातोः ण्यन्तात् सन्नन्तमिदमस्ति। स्विदधातोः णिच्, ततः सन्, सनः इडागमः, स्विद इ इसा, सनः सस्य षत्वं, स्विद इ इषा, धातोः द्वित्वं, स्विद स्विद इ इसा एवं खलु। एवम् अत्र अभ्यासात् परतः विद्यमानस्य सकारस्य आदेशप्रत्यययोः इत्यनेन सूत्रेण षत्वं प्राप्तम्। यतो हि षोपदेशः यन्धातुः वर्तते, अतः तस्य प्राप्तस्य षत्वस्य सस्विदि स्वदीनां च सः स्वदि सहीनां च इत्यनेन सूत्रेण निषेधः उच्यते। सिस्वदि इष गुणः अयादेशः च सिस्वदयिष। सिस्वदयिष णिचि परतः गुणः अपि भविष्यति खलु। सिस्वेदि इष, सिस्वेदि इष लघुपदगुणः अपि अस्ति खलु। अतः तदनन्तरं णिज्रूपस्य इकारस्य गुणः अयादेशः। सिस्वेद् अय इष, इष सिस्वेद इष एवं खलु। ततः सिस्वेद इष इति धातोः रूपाणि अधुना वदामः। सिस्वेद इषति, सिस्वेद इषतः, सिस्वेद इषन्ति, बहुवचने सिस्वेद इषन्ति, मध्यमपुरुषे सिस्वेद इषसि, सिस्वेद इषतः, सिस्वेद इषतः, सिस्वेद इषामि, सिस्वेद इषावः, सिस्वेद इषामः, लिटि परस्मैपदपक्षे। सिस्वेद इषाञ्चकार, सिस्वेद इषाञ्चक्रतुः, सिस्वेद इषाञ्चक्रुः, सिस्वेद इषाञ्चकर्थः, सिस्वेद इषाञ्चक्रतुः, सिस्वेद इषाञ्चक्र, सिस्वेद इषाञ्चकार, सिस्वेद इषाञ्चक्रुव, सिस्वेद नैव सिस्वेद इषाञ्चकर अणुत्तमो वा, सिस्वेद इषाञ्चक्रुव, सिस्वेद इषाञ्चक्रुम, भुविलिटि। सिस्वेद ईशां बभूव, सिस्वेद ईशां बभूवतुः, सिस्वेद ईशां बभूवुः, सिस्वेद ईशां बभूविथ, सिस्वेद ईशां बभूवथुः, सिस्वेद ईशां बभूव, सिस्वेद ईशां बभूविव नैव उत्तमपुरुष। सिस्वेद ईशां बभूव, सिस्वेद ईशां बभूविव, सिस्वेद ईशां बभूविम, असिलिटि। सिस्वेद ईशामासा, सिस्वेद ईशामासतुः, सिस्वेद ईशामासुः, सिस्वेद ईशामासिथ, सिस्वेद ईशामासतुः, सिस्वेद ईशामासा, सिस्वेद ईशामासा, सिस्वेद ईशामासिव, सिस्वेद ईशामासिम। ततः लुटि। सिस्वेद ईशिता, सिस्वेद ईशितारौ, सिस्वेद ईशितारः, सिस्वेद इषितासि, सिस्वेद इषितास्थः, सिस्वेद इषितास्थ, सिस्वेद इषितास्मि, सिस्वेद इषितास्वः, सिस्वेद इषितास्मः, लृटि। सिस्वेद इषिष्यति, सिस्वेद इषिष्यतः, सिस्वेद इषिष्यन्ति, सिस्वेद इषिष्यसि, सिस्वेद इषिष्यथः, सिस्वेद इषिष्यथ, सिस्वेद इषिष्यामि, सिस्वेद इषिष्यावः, सिस्वेद इषिष्यामः, लोटि। सिस्वेद इषतु, सिस्वेद इषतात्, सिस्वेद इषतां, सिस्वेद इषन्तु, सिस्वेद इष, सिस्वेद इषतात्, सिस्वेद इषतं, सिस्वेद इषता,
सिस्वेद ईशाणि सिस्वेद ईशाव सिस्वेद ईशाम। ततः लृङि विधिलिङि नैव लोट्लकारः जातः खलु, तदनन्तरं लङ्लकारः। असिस्वेद ईषत् असिस्वेद ईषताम् असिस्वेद ईषन् असिस्वेद ईषः असिस्वेद ईषतम् असिस्वेद ईषत असिस्वेद ईषम् असिस्वेद ईशाव असिस्वेद ईशाम। विधिलिङ्लकारे सिस्वेद ईषेत् सिस्वेद ईषेतां सिस्वेद ईषेयुः सिस्वेद ईषेः सिस्वेद ईषेतं सिस्वेद ईषेत सिस्वेद ईषेयं सिस्वेद ईषेव सिस्वेद ईषेम। आशीलिङ्गि सिस्वेद ईष्यात् सिस्वेद ईष्यास्तां सिस्वेद ईष्यासुः सिस्वेद ईष्याः सिस्वेद ईष्यास्तं सिस्वेद ईष्यास्त सिस्वेद ईष्यासं सिस्वेद ईष्यास्व सिस्वेद ईष्यास्म। लुङि असिस्वेद ईषीत् असिस्वेद ईशिष्टाम् असिस्वेद ईशिषुः असिस्वेद ईषीः असिस्वेद ईशिष्टम् असिस्वेद ईशिष्ट असिस्वेद ईशिषम् असिस्वेद ईशिष्व असिस्वेद ईशिष्म। लृङ्लकारे असिस्वेद ईशिष्यत् असिस्वेद ईशिष्यताम् असिस्वेद ईशिष्यन् असिस्वेद ईशिष्यः असिस्वेद ईशिष्यतम् असिस्वेद ईशिष्यत असिस्वेद ईशिष्यम् असिस्वेद ईशिष्याव असिस्वेद ईशिष्याम। सम्यक्। अग्रे सिस्वाद ईषति इति दृश्यते। तत्र अपि सस्विधि स्वदिसहीनाञ्च इत्यनेन सकारस्य सत्वमेव आदेशप्रत्यययोः इत्येतस्य बाधनाय। एवं खलु। अतः प्रकृतेपि तद् श्वद इति धातुः भवति, अण्यन्तात् सन्नन्तं रूपं भवति। स्वद इ इस स्वद इ इष उपधावृद्धिः स्वाद इ इष स्वाद इ इष स्वाद इ इष ह्रस्वः स्वाद इ इष हलादिशेषः स्वाद इ इष अभ्यास इत्थं सिस्वाद इ इष सिस्वादि इष गुणः अयादेशः सिस्वाद इष इति सन्नन्तः धातुः भवति। अत्र लटि सिस्वाद इषति सिस्वाद इषतः सिस्वाद इषन्ति सिस्वाद इषसि सिस्वाद इषथः सिस्वाद इषथः सिस्वाद इषामि सिस्वाद इषावः सिस्वाद इषामः। लिटि सिस्वाद ईशाञ्चकार सिस्वाद ईशाञ्चक्रतुः सिस्वाद ईशाञ्चक्रुः सिस्वाद ईशाञ्चकर्थ सिस्वाद ईशाञ्चक्रतुः सिस्वाद ईशाञ्चक्र सिस्वाद ईशाञ्चकार सिस्वाद ईशाञ्चक्रुव चकर सिस्वाद ईशाञ्चक्रुव सिस्वाद ईशाञ्चक्रुम। भुविरिटि सिस्वाद ईशां बभूव सिस्वाद ईशां बभूवतुः सिस्वाद ईशां बभूवुः सिस्वाद ईशां बभूविथ सिस्वाद ईशां बभूवथुः सिस्वाद ईशां बभूव सिस्वाद ईशां बभूव सिस्वाद ईशां बभूविव सिस्वाद ईशां बभूविम। असिरिटि सिस्वाद ईशामास सिस्वाद ईशामासतुः सिस्वाद ईशामासुः सिस्वाद ईशामासिथ सिस्वाद ईशामासतुः सिस्वाद ईशामास सिस्वाद ईशामास सिस्वाद ईशामासिव सिस्वाद ईशामासिम। लुटि सिस्वाद ईशिता सिस्वाद ईशितारौ सिस्वाद ईशितारः सिस्वाद ईशितासि सिस्वाद ईशितास्थः सिस्वाद ईशितास्थ सिस्वाद ईशितास्मि सिस्वाद ईशितास्वः सिस्वाद ईशितास्मः। लृटि सिस्वाद ईशिष्यति सिस्वाद ईशिष्यतः सिस्वाद ईशिष्यन्ति
सिस्वाद यिशिष्यसि सिस्वाद यिशिष्यथः सिस्वाद यिशिष्यथ सिस्वाद यिशिष्यामि सिस्वाद यिशिष्यावः सिस्वाद यिशिष्यामः लोटि सिस्वाद यिषतु सिस्वाद यिषतात् सिस्वाद यिषत्तां सिस्वाद यिषन्तु सिस्वाद यिष सिस्वाद यिषतात् सिस्वाद यिषतं सिस्वाद यिषता सिस्वाद यिषाणि सिस्वाद यिषाव सिस्वाद यिषाम ततः आम् लङ्लकारे असिस्वाद यिषत् असिस्वाद यिषताम् असिस्वाद यिषन् असिस्वाद यिषः असिस्वाद यिषतम् असिस्वाद यिषता असिस्वाद यिषम् असिस्वाद यिषाव असिस्वाद यिषाम विधिलिङ्गकारे सिस्वाद यिषयत् सिस्वाद यिषयतां सिस्वाद यिषेयुः सिस्वाद यिषयः सिस्वाद यिषेतं सिस्वाद यिषेत सिस्वाद यिषेयं सिस्वाद यिषेव सिस्वाद यिषेम आशीलिङ्गि सिस्वाद यिष्यात् सिस्वाद यिष्यास्तां सिस्वाद यिष्यासुः सिस्वाद यिष्याः सिस्वाद यिष्यास्तं सिस्वाद यिष्यास्त सिस्वाद यिष्यासं सिस्वाद यिष्यास्व सिस्वाद यिष्यास्म लुङि असिस्वाद यिषीत् असिस्वाद यिशिष्टाम् असिस्वाद यिशिशुः असिस्वाद यिशिष्ट असिस्वाद यिषीः असिस्वाद यिशिष्टम् असिस्वाद यिशिष्टा असिस्वाद यिशिषम् असिस्वाद यिशिष्व असिस्वाद यिशिष्म लृङ्लकारे असिस्वाद यिशिष्यत् असिस्वाद यिशिष्यताम् असिस्वाद यिशिष्यन् असिस्वाद यिशिष्यः असिस्वाद यिशिष्यतम् असिस्वाद यिशिष्यत असिस्वाद यिशिष्यम् असिस्वाद यिशिष्याव असिस्वाद यिशिष्याम इति अत्र रूपाणि भवन्ति। अन्तिमः धातुः वर्तते सः इति सूत्रे अत्रापि तद् अभ्यासेन परस्य ण्यन्तानाम् येषां सस्य स एव भवति इत्युच्यते। नाम अस्यापि अभ्यासेन परस्य ण्यन्तस्य सस्य स एव भवति न तु शः नाम आदेशप्रत्ययोः इत्येतस्य अत्र बाधः भवति नाम नियमाय इदं भवति इति भावः। सस्य स एव विधानं नियमाय यथा गत उदाहरणद्वये तद्वत् अत्रापि शहमर्षणे इति धातुः भवति पूर्वमस्माभिः पठितः वर्तते स तत्र साहयितुम् इच्छति इति अर्थे सः इति धातोः णिच् ततः सन् उपधावृद्धिः साह इ इसा षत्वं साह इ इषा ततः साह साह इ इषा सा साह इ इषा स साह इ इषा सि साह इ इषा सिसाहि इषा सिसाहे इषा अत्र तदेव आदेशप्रत्ययोः इत्यनेन षत्वं प्राप्तं भवति परन्तु एतेन तस्य सस्य स एव विधानं भवति विधानसामर्थ्यात् तु षत्वं न भवति। सिसाहे इषा सिसाहय इषा सिसाहयिष इति सन्नन्तः अण्यन्तात् सन्नन्तः धातुः अत्र सिद्धो भवति अस्य लटि सिसाहयिषति सिसाहयिषतः सिसाहयिषन्ति सिसाहयिषसि सिसाहयिषथः सिसाहयिषथ सिसाहयिषामि सिसाहयिषावः सिसाहयिषामः लिटि क्रीं लिटि सिसाहयिषाञ्चकार सिसाहयिषाञ्चक्रतुः सिसाहयिषाञ्चक्रुः सिसाहयिषाञ्चकर्थ सिसाहयिषाञ्चक्रतुः सिसाहयिषाञ् चक्र सिसाहयिषाञ्चकार सिसाहयिषाञ्चकर सिसाहयिषाञ्चक्रिव सिसाहयिषाञ्चक्रिम भूरिटि सिसाहयिषां बभूव सिसाहयिषां बभूवतुः सिसाहयिषां बभूवुः सिसाहयिषां बभूविथ सिसाहयिषां बभूवथुः सिसाहयिषां बभूव सिसाहयिषां बभूव सिसाहयिषां बभूविव सिसाहयिषां बभूविम असिलिटि
सिसाह ईशामास सिसाह ईशामासतुः सिसाह ईशामासुः सिसाह ईशामासिथ सिसाह ईशामासतुः सिसाह ईशामास सिसाह ईशामास सिसाह ईशामासिव सिसाह ईशामासिम लुटि सिसाह ईशिता सिसाह ईशितारौ सिसाह ईशितारः सिसाह ईशितासि सिसाह ईशितास्थः सिसाह ईशितास्थः सिसाह ईशितास्मि सिसाह ईशितास्वः सिसाह ईशितास्मः। ततः लृटि सिसाह ईशिष्यति सिसाह ईशिष्यतः सिसाह ईशिष्यन्ति सिसाह ईशिष्यसि सिसाह ईशिष्यथः सिसाह ईशिष्यथ सिसाह ईशिष्यामि सिसाह ईशिष्यावः सिसाह ईशिष्यामः। लोटि सिसाह ईशतु सिसाह ईशतात् सिसाह ईशतां सिसाह ईशन्तु सिसाह ईश सिसाह ईशतात् सिसाह ईशतं सिसाह ईशत सिसाह ईशाणि सिसाह ईशाव सिसाह ईशाम। लङि असिसाह ईशत् असिसाह ईशताम् असिसाह ईशन् असिसाह ईशः असिसाह ईशतम् असिसाह ईशत असिसाह ईशम् असिसाह ईशाव असिसाह ईशाम। विधिलिङि सिसाह ईशयत् सिसाह ईशयतां सिसाह ईशेयुः सिसाह ईशेयः सिसाह ईशेतं सिसाह ईशेत सिसाह ईशेयं सिसाह ईशेव सिसाह ईशेम। आशीलिङि सिसाह सिसाहयिष्यात् सिसाह ईष्यात् सिसाह ईष्यास्तां सिसाह ईष्यासुः सिसाह ईष्याः सिसाह ईष्यास्तं सिसाह ईष्यास्त सिसाह ईष्यासं सिसाह ईष्यास्व सिसाह ईष्यास्म। लुङ्लकारे असिसाह ईशीत् असिसाह ईशिष्टाम् असिसाह ईशिशुः असिसाह ईशीः असिसाह ईशिष्टम् असिसाह ईशिष्ट असिसाह ईशिषम् असिसाह ईशिष्व असिसाह ईशिष्म। दृङ्लकारे असिसाह ईशिष्यत् असिसाह ईशिष्यताम् असिसाह ईशिष्यन् असिसाह ईशिष्यः असिसाह ईशिष्यतम् असिसाह ईशिष्यत असिसाह ईशिष्यम् असिसाह ईशिष्याव असिसाह ईशिष्याम इति इमानि रूपाणि अत्र भवन्ति। अग्रे किं कथयति व्याख्याता कथयति सनि स्तौत्रिण्योरेव षण्यभ्यासात् इति नियमात् उत्तरखण्डस्य षत्वाभावे अभिसुसूषति इत्यत्र उपसर्गात् सुनोति सुवति इति अभ्यासस्य षत्वम् आशङ्क्याः स्थादिष्वेवेति मूले पश्यन्तु स्थादिष्वेव अभ्यासस्य इति नियमः नेयः एवं खलु तत्र स्थादिष्वभ्यासेन चाभ्यासस्य तत्सूत्रमपि नियमार्थमेव खलु अभ्यासात् परतः वा अनभ्यासात् परतः वा सर्वविधस्यापि सकारस्य षत्वं भवति। एतादृशः नियमः चेत् तर्हि स्थादिषु धातुष्वेव अन्यत्र न इति एवं खलु। उपसर्गात् सुनोति सुवति इत्यादि सूत्रे तु स्थासेनय नाम तत्र स्थासेनय सेधसि च सञ्जस्वञ्ज एते धातवः वर्तन्ते। सु धातुस्तु तत्र नास्ति सुनोति सुवतिः सुनोति सुनुतः सुन्वन्ति इत्यादि रूपाणि यस्य भवन्ति। अतः सु इति धातोः सकारद्वयस्यापि षत्वम् अत्र न भवति इति भावः एवं खलु। अतः अभिसूषति इति तत्र उदाहरणम् उच्यते। अस्य उदाहरणस्य अन्यानि यानि रूपाणि भवन्ति तानि रूपाणि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव प्रकरणे अस्माभिः उपसंहृतिं प्रति नीयते। तत्र
मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहृदिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्य तिङन्ते अस्य सन्प्रकरणस्य अस्माकं क्रमे 19 एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।